अनन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्तदीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय गण्यान्वितये नतयेतिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान्मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रदित्मं दद्विष्णाय ब्रह्मवदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराय दद्विप्रासो विपन्यभोजाग्रवाकं तस्समिन्दते विष्णाद्य ब्रह्मवदकं पर्याप्त्य अनन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्तदीप्ते सर्वमेव जय प्रदित्मं दद्विष्णाय ब्रह्मवदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराय दद्विप्रासो विपन्यभोजाग्रवाकं तस्समिन्दते विष्णाद्य ब्रह्मवदकं पर्याप्त्य अनन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्तदीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय गण्यान्वितये नतयेतिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान्मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रदित्मं दद्विष्णाय ब्रह्मवदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराय दद्विप्रासो विपन्यभोजाग्रवाकं तस्समिन्दते विष्णाद्य ब्रह्मवदकं पर्याप्त्य अनन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्तदीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय गण्यान्वितये नतयेतिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदभेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान्मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रदित्मं दद्विष्णाय ब्रह्मवदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराय दद्विप्रासो विपन्यभोजाग्रवाकं तस्समिन्दते विष्णाद्य ब्रह्मवदकं पर्याप्त्य